श्रीमद्रामायणे आदिकाव्ये किष्किन्धाकाण्डे 41 सर्गः। ततः प्रस्थाप्य सुग्रीवः तन्महद्वानरं बलम् दक्षिणां प्रेषयामास वानरानभिलक्षितान्। नीलमग्निसुतं चैव हनूमन्तं च वानरं पितामहसुतं चैव जाम्बवन्तं महौजसं सुहोत्रं च शरारिं च शरगुल्मं तथैव च गजं गवाक्षं गवयं सुषेणं वृषभं तथा मैन्दं च द्विविधं चैव विजयं गन्धमादनम् उल्कामुखमनङ्गं च हुताशनसुतावुभौ अङ्गदप्रमुखान् वीरान् वीरः कपिगणेश्वरः वेगविक्रमसम्पन्नान् सन्दिदेश विशेषवित्। तेषामग्रेसरं चैव महाबलमथाङ्गदं विधाय हरिवीराणाम् आदिशद्दक्षिणां दिशम्। ये केचन समुद्देशात् तस्यां दिशि सुदुर्गमाः कपीशः कपिमुख्यानां स तेषां समुदाहरत्। सहस्रशिरसं विन्ध्यं नानाद्रुमलतायुतं नर्मदां च नदीं रम्यां महोरगनिषेविताम्। ततो गोदावरीं रम्यां कृष्णवेणीं महानदीं वरदां च महाभागां महोरगनिषेविताम्। मेखलामुत्कलांश्चैव दशार्णनगराण्यपि अब्रवन्तीमवन्तीं च सर्वमेवानुपश्यत। विदर्भानृष्टिकांश्चैव रम्यान्माहिषकानपि तथा मत्स्यकलिङ्गांश्च कौशिकांश्च समन्ततः। अन्वीक्ष्य दण्डकारण्यं सपर्वतनदीगुहं नदीं गोदावरीं चैव सर्वमेवानुपश्यत। तथैवान्ध्रांश्च पुण्ड्रांश्च चोळान् पाण्ड्यांश्च केरलान्। अयोमुखश्च गन्तव्यः पर्वतो धातुमण्डितः विचित्रशिखरः श्रीमान् चित्रपुष्पितकाननः सुचन्दनवनोद्देशः मार्गितव्यो महागिरिः। ततस्तामापगां दिव्यां प्रसन्नसलिलाशयां तत्र द्रक्ष्यथ कावेरीं विहृतामप्सरोगणैः। तस्यासीनं नगस्याग्रे मलयस्य महौजसः द्रक्ष्यथादित्यसङ्काशम् अगस्त्यं ऋषिसत्तमम्। ततस्तेनाभ्यनुज्ञाताः प्रसन्नेन महात्मना ताम्रपर्णीं ग्राहजुष्टां तरिष्यथ महानदीम्। सा चन्दनवनैश्चित्रैः प्रच्छन्नद्वीपवारिणी कान्तेव युवती कान्तं समुद्रमवगाहते। ततो हेममयं दिव्यं
मुक्तामणिविभूषितं युक्तं कवाटं पाण्ड्यानां गताद्रक्ष्यथ वानराः। ततः समुद्रमासाद्य सम्प्रधार्यार्थनिश्चयम् अगस्त्येनान्तरे तत्र सागरे विनिवेशितः। चित्रसानुनगः श्रीमान् महेन्द्रः पर्वतोत्तमः जातरूपमयः श्रीमान् अवगाढो महार्णवम्। नानाविधैर्नगैः फुल्लैः लताभिश्चोपशोभितम् देवर्षियक्षप्रवरैः अप्सरोभिश्च सेवितम् सिद्धचारणसङ्घैश्च प्रकीर्णं सुमनोरमम् तमुपैति सहस्राक्षः सदा पर्वसु पर्वसु। द्वीपस्तस्यापरे पारे शतयोजनविस्तृतः अगम्यो मानुषैर्दीप्तः तं मार्गध्वं समन्ततः। तत्र सर्वात्मना सीता मार्गितव्या विशेषतः। स हि देशस्तु वध्यस्य रावणस्य दुरात्मनः राक्षसाधिपतेर्वासः सहस्राक्षसमद्युतेः। दक्षिणस्य समुद्रस्य मध्ये तस्य तु राक्षसी अंगारकेति विख्याता छायामाक्षिप्य भोजनी। एवं निस्संशयान् कृत्वा संशयान्नष्टसंशयाः मृगयध्वं नरेन्द्रस्य पत्नीममिततेजसः। तमतिक्रम्य लक्ष्मीवान् समुद्रे शतयोजने गिरिः पुष्पितको नाम सिद्धचारणसेवितः। चन्द्रसूर्यांशु सङ्काशः सागराम्बुसमाश्रयः भ्राजते विपुलैः शृङ्गैः अम्बरं विलिखन्निव। तस्यैकं काञ्चनं शृङ्गं सेवतेयं दिवाकरः श्वेतं राजतमेकं च सेवतेयन्निशाकरः। न तं कृतघ्नाः पश्यन्ति न नृशंसा न नास्तिकाः। प्रणम्य शिरसा शैलं तं विमार्गथ वानराः तमतिक्रम्य दुर्धर्षं सूर्यवान्नाम पर्वतः। अध्वना दुर्विगाहेन योजनानि 14। ततस्तमप्यतिक्रम्य वैद्युतो नाम पर्वतः सर्वकामफलैर्वृक्षैः सर्वकालमनोहरैः। तत्र भुक्त्वा वरार्हाणि मूलानि च फलानि च मधूनि पीत्वा मुख्यानि परं गच्छत वानराः। तत्र नेत्रमनःकान्तः कुञ्जरो नाम पर्वतः अगस्त्यभवनं यत्र निर्मितं विश्वकर्मणा। तत्र योजनविस्तारम् उच्छ्रितं 10 योजनं
शरणं काञ्चनं दिव्यं नानारत्नविभूषितम् तत्र भोगवती नाम सर्पाणामालयः पुरी विशालरथ्या दुर्धर्षा सर्वतः परिरक्षिता रक्षिता पन्नगैर्घोरैः तीक्ष्णदंष्ट्रैर्महाविषैः सर्पराजो महाघोरः यस्यां वसति वासुकिः निर्यायमार्गितव्या च सा च भोगवती पुरी तत्र चानन्तरोद्देशे ये केचन समावृताः तं च देशमतिक्रम्य महावृषभसंस्थितिः सर्वरत्नमयः श्रीमान् ऋषभो नाम पर्वतः गोशीर्षकं पद्मकं च हरिश्यामं च चन्दनं दिव्यमुत्पद्यते यत्र तच्चैवाग्निसमप्रभम् न तु तच्चन्दनं दृष्ट्वा स्प्रष्टव्यं तु कदाचन रोहिता नाम गन्धर्वाः घोरं रक्षन्ति तद्वनम् तत्र गन्धर्वपतयः पञ्च सूर्यसमप्रभाः शैलूषो ग्रामणीः शिक्षः शुको बभ्रुस्तथैव च रविसोमाग्निवपुषा निवासः पुण्यकर्मणाम् अन्ते पृथिव्या दुर्धर्षाः ततः स्वर्गजितः स्थिताः ततः परं नवः सेव्यः पितृलोकः सुदारुणः राजधानीयमस्यैषा कष्टेन तमसावृता एतावदेव युष्माभिः वीरवानरपुङ्गवाः शक्यं विचेतुं गन्तुं वा नातो गतिमतां गतिः सर्वमेतत्समालोक्य यच्चान्यदपि दृश्यते गतिं विदित्वा वैदेह्याः संनिवर्तितुमर्हथा यश्च मासान्निवृत्तोऽग्रे दृष्टासीतेति वक्ष्यति मत्तुल्यविभवो भोगैः सुखं स विहरिष्यति ततः प्रियतरो नास्ति मम प्राणाद्विशेषतः कृतापराधो बहुशः मम बन्धुः भविष्यति अमितबलपराक्रमा भवन्तः विपुलगुणेषु कुलेषु च प्रसूताः मनुजपतिसुतां यथा लभध्वम् तदधिगुणं पुरुषार्थमारभध्वम् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 41 सर्गः।